అందరికీ అండి ఈరోజు నేను చెప్పబోయే మంత్రము ప్రతిరోజు పదకొండు సార్లు చెప్పిస్తే మీకు ఖచ్చితంగా విజయం అనేది ఖచ్చితంగా సాధించగలరు జయత్యతి రాము లక్ష్మణ్చ మహాబల రాజా జయతి సుగ్రీవో రాఘవేణాభిపాలిత दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु स्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु स्रहरतः पादवैश्च अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु स्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु स्रहरतः पादवैश्च अर्धयित्वा पुरीं मभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु स्रहरतः पादवैश्च अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसां जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तुस्रहरतः पादवैश्च सहस्रशः अर्धयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धारो गमिष्यामि मिषतां सर्वराक्षसाम्